ॐ अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्ठुप्छन्दः सीताशक्तिः श्रीमद् हनुमान्कीलकं श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः ध्यानम् ध्यायेदाजानुबाहुं धृतसरधनुषं बद्धपद्मासनस्थं पीतं वासोऽवसानं नवकमलदलस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढ सीतामुखकमलमिलल्लोचनं नीरदाभं। नालङ्कारदीप्तं दधतमुरुजटामण्डलं रामचन्द्रं स्तोत्रं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं ध्यात्वा रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं शासितू न धनुर्बाणपाणिं स्वलीलया जगत्रातुम् आविर्भूतमजं विभुं रामरक्षां पठेत् प्राज्ञः पापग्निं सर्वकामदाम् मे राघवः पातु फालं दशरथात्मजः कौसल्येयोदृशौ पातु विश्वामित्रः प्रियः श्रुति घ्राणं पातुमखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुतः पातु भुजौ भग्नेशकार्मुकः करो सीतापतिः पातु हृदयं जामदग्न्यजित् मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवेशः कटिं पातु हनुमत्प्रभुः ऊरु रघुत्तमः पातु रक्षकुलविनाशकृत् जानुनी सेत् कृत्पातु जङ्घे दशमुखान्तकः पादो विभीषणश्रीद पातु रामोऽखिलं वपुः एतां रामवलोपेतं रक्षां यः सुकृति पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत् पातालभूतलव्योम चारिणश्चिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापै भुक्तिं मुक्तिं च विन्दती जगज्जैत्रैकमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारये करस्था सर्वसिद्धयः यो रामकवचं स्मरेत् अव्याहताज्ञ सर्वत्रा लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामिमां हरः तथा लिखितवान् प्रातः प्रबुद्धौ बुधकौशिकः कल्पवृक्षाणां विरामः सकलापदम् अभिरामस्त्रिलोकानां रामः श्रीमांसनः प्रभुः तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ जी फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ पुत्रौ दशरथस्यैतौ भ्रातरौ रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठा सर्वधनुष्मतां रक्षः कुलनिहन्तारौ त्रायेतां नो रघोत्तमौ आत्मसज्यधनुषा विशुस्पृश वक्षया सु रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छतां सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन् मनोरधाम्नस्य रामः पातु स लक्ष्मणः रामो दासरधिसूरो लक्ष्मणानुचरो बली काकुत्सः पुरुषः पूर्णः कौसल्येयो रघोत्तमः वेदान्तवेद्यो यज्ञे स पुराणपुरुषोत्तमः जानकी वल्लभ श्रीमान्प्रमेयपराक्रमः इत्येतानि जपेन् नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादश्यामम् पद्माक्षं पीतवासनं स्थुवन्ति नाभिर्दिव्यैर्णते संसारिणो नराः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभि रामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय राम रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम, श्री राम, राम भरता श्रीराम राम रामरणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणो मनसा स्मरामि श्रीरामचन्द्रचरणो वचसा गृह्णामि श्रीरामचन्द्रचरणो शिरसा नमामि श्रीरामचन्द्रचरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रोदयालुः नान्यं जानेनैव जाने न जाने, जाने। दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मज पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्यः कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं भर्जनं भवबीजानां मर्जनं तर्जनं यमदूतानां राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निसाचरचमु रामाय तस्मै नमः रामन्नासि परायणं परतरं रामस्य दासोऽस्म्यहम् रामे चित्तलय सदा भवतु मे भो राम मामुद्धरा श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राणने श्रीराम राम, श्री राम, राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनामवरानने इति श्रीबुधकौशिकमुनिविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णं श्रीराम जय राम जय जय राम